ओम श्री साईनाथाय नमः। ओम लक्ष्मी नारायणाय नमः। ओम कृष्ण शोमारुद्याद्रूपाय नमः। ओम शेषशायिने नमः। ओम गोदावरी तटशिलदिवासने नमः। भक्तरुदालयाय नमः। ओम सर्वान्निलयाय नमः। भूतावासाय नमः। भूतभविष्योद्भावरजिताय नमः। कालातीताय नमः। ओम कालाय नमः। ओम कालकालाय नमः। ओम कालदर्भदमनाय नमः। मृत्युंजयाय नमः। अमर्त्याय नमः। अमर्त्यामयप्रदाय नमः। जीवाधाराय नमः। सर्वाधाराय नमः। भक्तावन समर्थाय नमः। भक्तावन प्रतिज्ञाय नमः। वन्दस्त्रदाय नमः। आरोग्यक्षमदाय नमः। धनमांगल्यप्रदाय नमः। रुद्रसिद्धिदाय नमः। पुत्रमित्रकलत्रबन्धुदाय नमः। योगक्षेमवहाय नमः। पदबान्धवाय नमः। मार्गबन्धवे नमः। भुक्तिमुक्तिस्वर्गापोर्गदाय नमः। प्रियाय नमः। प्रीतिवर्धनाय नमः। अन्तर्यामिणे नमः। सच्चिदात्मने नमः। नित्यानन्दाय नमः। परमसुखदाय नमः। परमेश्वराय नमः। परब्रह्मणे नमः। परमात्मने नमः। ज्ञानस्वरूपिणे नमः। जगदपित्रे नमः। भक्तानां मातृधातृपितामहाय नमः। भक्ताभयप्रदाय नमः। भक्तपराधीनाय नमः। भक्तानुग्रहकर्ताराय नमः। शरणागतवत्सलाय नमः। भक्तिशक्तिप्रदाय नमः। ज्ञानवैराग्यदाय नमः। प्रेमप्रदाय नमः। संशय हृदय दौर्बल्य पापकर्मासनाक्षयकराय नमः। हृदय ग्रंथिभेदकाय नमः। कर्मध्वंसने नमः। शुद्धसत्त्वस्थिताय नमः। गुणातीत गुणात्मने नमः। अनन्तकल्याणगुणाय नमः। अमितपराक्रमाय नमः। जैने नमः। दुर्दर्शाक्षोभ्याय नमः। पराजिताय नमः। त्रिलोकेषु विघातगताय नमः। शक्यरहिताय नमः। सर्वशक्तिमूर्तये नमः। स्वरूपसुन्दराय नमः। सुलोचनाय नमः। बहुरूपविश्वमूर्तये नमः। रूपाव्यक्ताय नमः। चिन्त्याय नमः। सूक्ष्म्याय नमः। सर्वान्तर्यामिणे नमः। मदोभागतीताय नमः। प्रेममूर्तये नमः। सुलभदुर्लभाय नमः। असाह्य साह्याय नमः। अनाथनाथ दीनबन्धवे नमः। सर्वभारभृते नमः। अकर्माणैककर्म सुकर्मिणे नमः। पुण्यश्रवणकीर्तनाय नमः। तीर्थाय नमः। वासुदेवाय नमः। सतांगतये नमः। सत्प्राणाय नमः। लोकनाथाय नमः। पावनानगाय नमः। अमृतांशवे नमः। भास्कर प्रभाय नमः। ओम ब्रह्मचर्य तपश्चर्यादि सुव्रताय नमः। सत्यधर्मपरायणाय नमः। सिद्धेश्वराय नमः। सिद्ध संकल्पाय नमः। योगेश्वराय नमः। भगवते नमः। भक्तवत्सलाय नमः। सत्पुरुषाय नमः। पुरुषोत्तमाय नमः। सत्यतत्त्वबोधकाय नमः। कामादि षड्वैरविध्वंसने नमः। अभेदानन्दानुप्रदाय नमः। समसर्वमत सम्मताय नमः। श्री दक्षिणामूर्तये नमः। श्री वेंकटेश्वरमणाय नमः। अद्भुतानन्दचर्याय नमः। प्रबन्धार्त्याय नमः। संसार सर्वदुःखक्षकराय नमः। सर्ववित् सर्वदोकाय नमः। सर्वान्तरवैस्थिताय नमः। सर्वमंगलकराय नमः। सर्वाभीष्टप्रदाय नमः। समर्थ सन्मार्ग स्थापनाय नमः। ओम श्री समर्थ सद्गुरु साईनाथ महाराज की जय। ओम श्री साईनाथाय नमः। ओम श्री साईनाथाय नमः। ओम श्री साईनाथाय नमः।